ఓం శ్రీ సాయిరామ్. భగవాన్ శ్రీ సత్యసాయి బాబా వారి దివ్య చరణార విందాలకు అనంతకోటి ప్రణామాలు సమర్పించుకుంటూ ప్రేక్షక శ్రోతలందరినీ ఈనాటి వేదం శిక్షణ తరగతికి సాదరంగా ఆహ్వానిస్తున్నాం. చమకం శిక్షణను మనం కొనసాగిస్తూ ఈనాడు 9, 10వ అనువాకాలని మనం నేర్చుకుందాం. కార్యక్రమాన్ని ప్రారంభించే ముందు గణపతి ప్రార్థనను మనం చెప్పుకుందాం. गणानान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु. गणेशाय नमः. सरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरिः ఓం. మొట్టమొదటిగా 9వ అనువాకం మనం నేర్చుకుందాం. నేను ఒకసారి చెప్తాను, తిరిగి 2 సార్లు మీరు రిపీట్ చేయండి. అగ్నిశ్చ మే ఘర్మశ్చ మే अग्निश्च मे घर्मश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे अर्कश्च मे सूर्यश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मेऽश्वमेधश्च मे प्राणश्च मेऽश्वमेधश्च मे प्राणश्च मेऽश्वमेधश्च मे पृथिवी च मे दितिश्च मे पृथिवी च मे दितिश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे दितिश्च मे द्यौश्च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलयोर्दिशश्च मे शक्वरीरङ्गुलयोदिशश्च मे शक्वरीरङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तामृक् मे यज्ञेन कल्पन्तामृक् मे यज्ञेन कल्पन्तामृक् मे साम च मे स्तोमश्च मे साम च मे स्तोमश्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे यजुश्च मे दीक्षा च मे यजुश्च मे दीक्षा च मे तपश्च मरुतुश्च मे तपश्च मरुतुश्च मे तपश्च मरुतुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या व्रतं च मे होरात्रयोर्वृष्ट्या व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् बृहद्रथन्तरे च मे यज्ञेन कल्पेताम्. ఇప్పుడు 9వ అనువాకాన్ని పూర్తిగా చెప్పుకుందాం. अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मेऽश्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तामृक् मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम्. ఇప్పుడు మనం 10వ అనువాకాన్ని నేర్చుకుందాం. गर्भाश्च मे वत्साश्च मे गर्भाश्च मे वत्साश्च मे गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे त्रयविश्च मे त्रयवी च मे त्रयविश्च मे त्रयवी च मे दित्यवाच्च मे
दित्यौहि च मे दित्यवाच्च मे दित्यौहि च मे दित्यवाच्च मे दित्योहि च मे पञ्चाविश्च मे पञ्चावी च मे पञ्चाविश्च मे पञ्चावी च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे त्रिवत्सश्च मे त्रिवत्सा च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौहि च मे तुर्यवाच्च मे तुर्यौहि च मे तुर्यवाच्च मे तुर्यौहि च मे पष्टवाच्च मे पष्ठौहि च मा पष्ठवाच्च मे पष्ठौहि च मा पष्ठवाच्च मे पष्ठौहि च मा उक्षा च मे वशा च मा उक्षा च मे वशा च मा उक्षा च मे वशा च मा ऋषभश्च मे वेहच्च मे ऋषभश्च मे वेहच्च मे ऋषभश्च मे वेहच्च मे अनड्वाञ्च मे धेनुश्च मा अनड्वाञ्च मे धेनुश्च मा अनड्वाञ्च मे धेनुश्च मा आयुर्यज्ञेन कल्पताम् आयुर्यज्ञेन कल्पताम् आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पतागश्रोत्रं यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पतागुश्रोत्रं यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पतागुश्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् ఒకసారి మనం ఈ చమకంలోని 10వ అనువాకాన్ని కలిపి ఒకసారి చెప్పుకుందాం. गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे दित्यवाच्च मे दित्योहि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौहि च मे पष्ठवाच्च मे पष्ठौहि च म उक्षा च मे वशा च म ऋषभश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पतागुश्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च
न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर हरिः ओं तत्सत् श्री साईश्वरार्पणमस्तु ओम शांति शांति शांति।